ॐ अस्य श्रीरुद्रकवचम्। ॐ अस्य श्रीरुद्रकवचस्तोत्रमहामन्त्रस्य दूर्वासर्षि अनुष्टुप् छन्दः त्र्यम्बकरुद्रो देवता ह्रां बीजं श्रीं शक्ति ह्रीं कीलकं मम मनसोऽभीष्टसिद्ध्यर्थे जपे विनियोग ह्रामित्यादिषड्बीजे षडङ्गन्यासः। शान्तं पद्मासनस्थं शशिधरं मकुटं पञ्चवक्त्रं त्रिनेत्रं शूलं वज्रं च खड्गं परशुमभयदं दक्षभागे महन्तं नागं पाशं च घण्टां प्रलयहुत्तवहं साङ्कुशं वामभागे नानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि। प्रणम्य शिरसा देवं स्वयंभु परमेश्वरम् एकं सर्वगतं देवं सर्वदेवमयं विभुम्। रुद्रवरम प्रवक्ष्यामि अङ्गप्राणस्य रक्षये अहोरात्रमयं देवं रक्षार्थं निर्मितं पुरा। रुद्रो मे जाग्रतः पातु पातु पार्श्वौ हरस्तथा शिरो मे ईश्वर पातु ललाटं नीललोहितः। नेत्रयोस्त्र्यम्बकः पातु मुखं पातु महेश्वर कर्णयो पातु मे शम्भु नासिकायं सदाशिवः। वागीश पातु मे जिह्वामोष्ठौ पात्वम्बिकापतिः श्रीकण्ठ पातु मे ग्रीवां बाहो चैव पिनाकधृत्। हृदयं मे महादेव ईश्वरो व्यात् सनान्तरं नाभिं कटिं च वक्षश्च पातु सर्वं उमापतिः। बाहुमध्यान्तरं चैव सूक्ष्मरूपः सदाशिवास्वरन् रक्षतु मेश्वरो गात्राणि च यथाक्रमम्। वज्रं च शक्तिदं चैव पाशाङ्कुशधरं तथा गण्डशूलधान् नित्यं रक्षतु त्रिदशेश्वर। प्रस्थानेषु पदे चैव वृक्षमूले नदीतटे सन्ध्यायां राजभवने विरूपाक्षस्तु पातु माम्। शीतोष्णादथ कालेषु तु हिन्द्रुमुकन्तके निर्मनुष्ये समे मार्गे पाहि मां वृषभध्वज। इत्येतद्रुद्रकवचं पवित्रं पापनाशनं महादेव प्रसादेन दुर्वासमुनिकल्पितम्। समाख्यातं समासेन न भयं तेन विद्यते प्राप्नोति परमारोग्यं पुण्यमायुष्यवर्धनम्। विद्यार्थी लभते विद्यां धनार्थी लभते धनं कन्यार्थी लभते कन्यां न भय विन्दते क्वचित्। अपुत्रो लभते पुत्रं मोक्षार्थी मोक्षमाप्नुयात्। त्राहि त्राहि महादेव त्राहि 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 मय। त्राहि मां पार्वतीनाथ त्राहि मां त्रिपुरन्तक। पाशं खट्वाङ्गदिद्यास्त्रं त्रिशूलं रुद्रमेव च। नमस्करोमि देवेश त्राहि मां जगदीश्वर। शत्रुमध्ये सभामध्ये ग्राममध्ये गृहान्तरे गमने गमने चैव त्राहि मां भक्तवत्सल। त्वं चित्तमादितश्चैतपं बुद्धिस्तं परायणम्। कर्मणा मनसा चैव पं बुद्धिश्च यथा सदा सर्वधर्भयं छिन्दि सर्वशत्रुन्निवत्याय।